लोकं च धनधान्य च स्थिते देवात्मनं च कंठेवता शक्रादि जायते देवं कृतः चूर्णको देवं ततो बहुबान्धवं सहचारिते कन्यते च प्रमोदनं धनाधर्मं इह लोकं यदा देवे सुखं भक्ते जायते लक्ष्यहारे यदा रूपे तक्यते च अंतरक्यते भूपस्य कामं तक्यते च नमः एते स्कंदपुराणे वा खंडे श्री सत्यनारायण वर्ष कथा तृतीयोध्याय श्री सतदेव भगवान जी की जय। बोलिए श्री वृंदावन बिहारी लाल की जय। चतुर्थो अध्याय श्री श्रोतो वाचाया से नृपते जितेन्द्र शतवादी जयो देवानां प्रति देने देने धना दत्वां वार्जातस्ते च राज्ञां सती भद्रशैला नदी तीरे तस्य वर्ताम् एक रेते च समागतः जतकृ त्वां बहुतणं प्रासते परिपूजते नावं च तीरे जगमयः तटं प्रतिकृ त्वां जतकृ त्वां दायते विनितां साधु मांसिते च वे भक्ति चेतनं कृष्यते च प्रशंसां श्रीयते च वासनं देवं पूजां श्रीदते विष्णु लोकात्मनं च यथा रूपे तक्यते च ततोऽहं सर्वदा सर्वकार्येषु नास्ति तेषां न जायते ध्रुवं ताहिते वर्तमानं गृहाणां तथा कथामे वर्तते चैवे क्रेशते च स्वत्वदेवं कृत्वां वार्जा सतदायते पूर्णगर्भे तायते जाते बलिकां जाते निर्मलः देने देने ब्राह्मणस्य शुक्लपक्षे जथा राशे ततो वनिकां तस्य जातकर्मण्ये समाचरेत नाना कलावती चेतना कृत्वां ततो लीलावती प्रायः स्वामी मधुरवाचं करोयसे किं कमर्थं पौरं च संकल्पिता वर्ताय साधु विवाहे च करिष्यामि वर्तते कर्तां मेते च भार्यते तैसे जगमयः नगरं प्रत्यहे ततः कलावते कन्यां बहुबन्धन देवं प्रेतते च कृत्वां कन्यासे तते च सकितुक्यते च वेके त्रेतायते च प्रसन्नोत्रायते देवं बद्धो धर्मं च विवाहे च कन्यावरं श्रेष्ठे च गोपणे च वे कृत्वां ततो वाञ्छितस्य एते सिंहचरितस्य गुण्यात्मनं यथा लोके परिपूजतं काव्यं च कृत्वां यथा लोके प्रीतिमां धनं जाते ततः कालेन निजाश्रम विराजे वनिकं सोऽपि च जाते सर्वदं सोऽपि च बान्धवं जत्वार्जिते न गोचेत संसरिमतः तायते काले च तु सत्यनारायणं प्रभो त्रैवाष्टां प्रतिदारुणं कठिनश्च दुःखितश्च भवेशन्ति काले विष्णु तथा रूपे जक्षते च प्रसिद्धितं काले जायते देवे तक्यते च नमो नमो धनधान्य च शोयते शीघ्रं ततो देवात्मनं च वनिकं भासते च वनिकस्तते क्रयतो यथा लोकम् एते स्कंदपुराणे वा खंडे श्री सत्यनारायण वर्ष कथा चतुर्थो अध्याय श्री सतदेव भगवान जी की जय। बोलिए श्री वृंदावन बिहारी लाल की जय। पंचमो अध्याय श्री श्रोतो